अथ श्रीमद् रामायणे आदिकाव्ये सुन्दरकाण्डे अष्टात्रिंशः सर्गः। ततः स कपिशार्दूलस्तेन वाक्येन हर्षितः सीतामुवाच तच्छ्रुत्वा वाक्यं वाक्यविशारदः युक्तरूपं त्वया देवी भाषितं शुभदर्शने सदृशं स्त्रीस्वभावस्य साध्वीनां विनयस्य च स्त्रीत्वं न तु समर्थं हि सागरं व्यतिवर्तितुम् मामादिष्टाय विस्तीर्णं शतयोजनमायतम् द्वितीयं कारणं यच्च ब्रविषि विनयान्विते रामधन्यस्यानार्हामि संस्पर्शमिति जानकी एतत्ते देवि सदृशं पत्न्यास्तस्य महात्मनः काह्यान्या त्वमृते देवि ब्रूयद्वचनमीदृशम् श्रोष्यते चैव काकुत्सः सर्वं निरवेशर्हत चेष्टितं यत्त्वया देवी भाषितं मम चाग्रतः कारणैर्बहुभिर्देवी रामप्रियचिकीर्षया स्नेहप्रस्कन्नमनसा मयैतत् समुदीरितं लङ्काया दुष्प्रवेशात्वात् दुस्तरत्वान्महोदधेः सामर्थ्यादात्मनश्चैव मयेतत् समुदीरितम् इच्छामि त्वां समानेतुम् अद्यैव रघुबन्धुना गुरुस्नेहेन भक्त्या च नान्यत्तैतदुदाहृतम् यदि नोत्सहसे यातुं मया सार्थमनिन्दिते अभिज्ञानं प्रयच्छ त्वं जानीयाद्भगवो हि तत् एवमुक्ता हनुमता सीता सुरसुतोपमा उवाच वचनं मन्दं बाष्पप्रग्रथिताक्षरम् इदं श्रेष्ठमभिज्ञानं ब्रूयास्त्वं तु मम प्रियम् शैलस्य चित्रकूटस्य पादे पूर्वोत्तरे पुरा तापसाश्रमवासिन्यप्राज्यमूलफलोदके तस्मिन् सिद्धाश्रमे देशे मन्दाकिन्या ह्युदूरतः तस्योपवनषण्डेषु नानापुष्पसुगन्धिषु व्रीहुच्च सलिल्किन्लातवाङ्के समुपाविशम् ततो मांससमायुक्तो वायसः पर्यतुण्डयत् तमहं लोष्टमध्यम्य वारयामस्मि वायसम् धारयन् स च मां काकस्तत्रैव परिलीयते नाच्युप्यपारमन्मांसात् भक्षार्थी बलिभोजनः उत्कर्षन्त्यां च रसानां क्रुद्धायां मयि पक्षिणी स्रस्यमाने च वसने ततो दृष्टा त्वया ह्यहम् त्वयापहसता चाहं क्रुद्धा संलज्जिता तथा भक्षगृद्रेण काकेन धारिता त्वामुपागता आसीनस्य च ते श्रान्ता पुनरत्सङ्गमाविशम् क्रुध्यन्ती च प्रवृष्टेन त्वयाहं परिसान्विता बाष्पपूर्णमुखी मन्दं चक्षुषी परिमार्जति लक्षिताहं त्वया नाथ वायुसेन प्रकोपिता परिश्रमात् प्रसुप्ता च राघवाङ्केऽप्यहं चिरम् पर्यायेण प्रसुप्तश्च ममाङ्के भरताग्रजः स तत्र पुनरेवादावायसः समुपागमत् ततः सुप्तप्रबुद्धां मां रामस्यां कात्समुत्थितां वायसश्च हसागम्य विददारस्तनान्तरे पुनः पुनरतोत्पत्य विददारसमां भृशम् ततः समुक्षितो रामो मुक्तैः शोणितबिन्दुदुभिः
वायुसेन ततस्तेन बलवत्क्लिश्यमानया समायावोदितः श्रीमान् सुखसुप्तः परन्तपः समां दृष्ट्वा महाबाहुर्वितुन्नां स्तनयोस्तदा आसीविष इव क्रुद्धः स्वसन् वाक्यमभाषत केन तेनागनासूरु विक्षतं वै स्तनान्तरम् क्रीडति सूरुषेण पञ्चवक्त्रेण भोगिना वीक्षमाणस्ततस्तं वै वायसं समुधैक्षत न कैसुरुधिरैस्तीक्ष्णैर्मामेवाभिमुखं स्थितम् पुत्रः किल सक्रस्य वायसः पततां वरः धरान्तरगतः शीघ्रं पवनस्य गतौ समः ततस्तस्मिन् महाबाहु कोपसंवर्तिते क्षणः वायसे कृतवान् क्रूरां मतिं मतिमतां वरः सदर्भं संस्ताराद्गृह्या ब्राह्मेणास्त्रेण योजयत् सदीप्त इव कालाग्निर्जुज्ज्वालाभिमुखो द्विजम् सतं प्रदीप्तं चिक्षेपदर्भं तं वायसं प्रति ततस्तं वायसं दर्भः सोऽम्भरेणुजगामः अनुसृप्तस्तदा काको जगाम विविधां गतिं लोककाम इमं लोकं सर्वं वै विचचारः सपित्रा च परित्यक्तः सुरैश्च समहर्षिभिः त्रीन् लोकान् सम्परिक्रम्य तमेव शरणं गतः सतं निपतितं भूमौ शरण्यः शरणागतं वदार्हमपि काकुत्सः कृपया पर्यपालयत् न शर्म लब्ध्वा लोकेषु तमेव शरणं गतः परिद्यूनं विषण्णं च स तमायान्तमब्रवीत् मोगं कर्तुं न शक्यं तु ब्रह्मामस्त्रं तदुच्यताम् हीनस्तु दक्षिणाक्षित्वत्सर इत्यतसोऽब्रवीत् ततस्तसाक्षी काकस्य हीनस्तिस्मिंस्तदक्षिणम् दत्त्वा स दक्षिणं नेत्रं प्राणेभ्यः परिरक्षितः स रामाय नमस्कृत्वा राज्ञे दशरथाय च विस्पृष्टस्तेन वीरेण प्रतिपेद स्वमालयम् मत्कृते काकमात्रे तु ब्रह्मास्त्रं समुदीरितम् कास्मद्यो मां हरत्वत्तः क्षमसे तं महीपते स कुरुष्व महोत्साहा कृपां मयि नरर्षभा त्वया नाथपतिनाथा ह्यनाथा इव दृश्यते आनृशंस्यं परो धर्मस्त्वत्त एव मया श्रुतः जानामि त्वां महावीर्यं महोत्साहं महाबलम् आपारपारमक्षोभ्यं गाम्भीर्यात् सागरोपमम् भर्तारं ससमुद्राय धरण्या वासवोपमम् एवमस्त्रविदां श्रेष्ठो सत्यवान् बलवानपि किमर्धमस्त्रं रक्षस्सु नययो यति राघवः न नागनापि गन्धर्वानासुरानमरुद्गणाः रामस्य समरे वेगं सक्ता प्रतिसमाधितुम् तस्य वीर्यवतः कच्चित् यद्यस्ति मयि सम्भ्रमः किमर्थं न शरैस्तीक्ष्णैः क्षयं नयति राक्षसान् भ्रातुरादेशमादाय लक्ष्मणो वा परन्तपः कस्य हेतोर्न मां वीरः परित्राति महाबलः यदि तौ पुरुषव्याघ्रौ वाय्वग्निसमतेजसौ सुराणामपि दुर्दुर्षौ किमर्थं मामुपेक्षतः ममैव दुष्कृतं किञ्चित् महदस्ति न संशयः समत्तावपि तौ यन्मां नावेक्षते परन्तपौ
वैदेह्या वचनं श्रुत्वा कर्णुं साश्रुभाषितम् अथाब्रवीन्महातेजा हनुमान् मारुतात्मजः त्वच्चोकविमुखो रामो देवी सत्येन मे शपे रामे दुःखाविपन्ने च लक्ष्मणः परितप्यते कथञ्चिद्भवति दुष्टानकालः परिशोचितुम् इमं मुहूर्तं दुःखानां द्रक्ष्यस्तनमनिन्दिते तावुभौ पुरुषव्याघ्रौ राजपुत्रौ महाबलौ त्वद्दर्शनकृतोत्साहो लङ्कां भस्मीकरिष्यतः हत्वा च समरे क्रूरं रावणं सह बान्धवम् राघवस्त्वां विशालाक्षी नेष्यति स्वां पुरीं प्रति ब्रूहि यद्राघवो वाचा लक्ष्मणश्च महाबलः सुग्रीवो वापि तेजस्वी हरयोऽपि समागताः इत्युक्तवती तस्मिन् च सीता सुरसुतोपमा उवाच शोकसन्तप्ता हनुमन्तं प्लवङ्गमम् कौसल्यालोकभर्तारं सुषुवेयं मनस्विनी तं ममात्ते सुखं पृच्छ शिरसा चाभिवादय स्रजश्च सर्वरत्नानि प्रियायाश्च वराङ्गणाः ऐश्वर्यं च विशालायां पृथिव्यामपि दुर्लभम् पितरं मातरं चैव सम्मान्याभिप्रसाद्य च अनुप्रव्रजितो रामं सुमित्रायेन सुप्रजाः आनुकूल्येन धर्मात्या त्यक्त्वा सुखमनुत्तमम् अनुगच्छति काकुत्सं भ्रातरं पालयन् वने सिंहस्कन्दो महाबाहुर्मनस्वी प्रियदर्शनः पितृवद्वर्तते रामे मातृवनां ममं समाचरन् ह्रियमाणां तथा वीरो न तु मां वेद लक्ष्मणः वृद्धोपसेवि लक्ष्मीवान् शक्तो न बहुभाषिता राजपुत्रप्रियः श्रेष्ठः सदृशस्वसुरस्य मे मम प्रियतरो नित्यं भ्राता रामस्य लक्ष्मणः नियुक्तो धुर्यस्यां तु तामुद्वहति वीर्यवान् यं दृष्ट्वा राघवो नैव वृत्तमार्यमनस्मुरेत् सममार्ताय कुशलं वक्तव्यो वचनान् मम मृदुर्नित्यं शुचिर्दक्ष प्रियो रामस्य लक्ष्मणः यदा हि वानरश्रेष्ठ दुःखक्षयकरो भवेत् त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमा राघवस्त्वत् समारम्भात् मयि यत्नपरो भवेत् इदं ब्रूयाच्च मे नाथं सूरं रामं पुनः पुनः जीवितं धारयिष्यामि मासं दशरथात्मजा ऊर्ध्वं मासान्न जीवेयं सच्चेनाहं ब्रवीमि ते रावणेनोपुराद्धां मां निकृत्या पापकर्मणा त्रातुमर्हसि वीरत्वं पाताळादिव कौशिकीं ततो वस्त्रगतं मुक्त्वा दिव्यं चूडामणिं शुभं प्रदेयो राघवायेति सीता हनुमते ददौ प्रतिगृह्या ततो वीरो मणिरत्नमनुत्तमम् अङ्गुल्या योजयामास नह्यस्य प्रभवद्भुजः मणिरत्नं कपिवीरप्रतिगृह्याभिवाद्य च सीतां प्रदक्षिणं कृत्वा प्रणतः पार्श्वत्वत्थितः हर्षेण महता युक्तः सीता दर्शनजेन सह हृदयेन गतो रामं शरीरेण तु विष्टितः मणिवरमुपगृह्यातं महार्हं जनकन्नुपात्मजया धृतं प्रभावात् गिरिरिव पवनावधूतमुक्तः सुखिता मनः प्रतिसङ्क्रमं प्रपेदे। इत्यार्षे श्रीमद् रामायणे आदिकाव्ये सुन्दरकाण्डे
अष्टात्रिंशः सर्गः। अथ श्रीमद् रामायणे आदिकाव्ये सुन्दरकाण्डे एकोनचत्वारिंशः सर्गः। मणिं दत्त्वा ततः सीता हनुमन्तमता ब्रवीत् अभिज्ञानमभिज्ञातम् एतद्रामस्य तत्त्वतः। मणिं तु दृष्ट्वा रामो वै त्रयाणां संस्मरिष्यति। वीरो जनन्या मम च राज्ञो दशरथस्य च। स भूयास्त्वं समुत्साहे चोदितो हरिसत्तमाम्। अस्मिन् कार्यसमारम्भे प्रचिन्तय यदुत्तरम्। त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमाम्। हनूमान् यत्नमास्ताय दुःखक्षयकरो भव। तस्य चिन्तयतो यत्नो दुःखक्षयकरो भवे। सततेति प्रतिज्ञाया मारुतिर्भीमविक्रमः। शिरसा वन्द्य वैदेहीं गमनायोपचक्रमे। ज्ञात्वा सम्प्रस्थितं देवी वानरं मारुतात्मजम्। बाष्पगद्गदया वाचा मैथिली वाक्यमब्रवीत्। कुशलं हनुमान् ब्रूयाः सहितौ रामलक्ष्मणौ। सुग्रीवं च सहामात्यं वृद्धान् सर्वान् च वानरान्। ब्रूयास्त्वं वानरश्रेष्ठकुशलं धर्मसंहितम्। यथा स च महाबाहुर्मां तारयति राघवः। तस्माद्दुःखाम्बुसंरोधा त्वां समाधातुमर्हसि। जीवन्ति मां यथा रामः सम्भावयति कीर्तिमान्। तत्तथा हनुमान् वाच्यं वाचा धर्ममवाप्नुहि। नित्यमुत्साहयुक्ताच्च वाचः श्रुत्वा त्वयेरिताः। वर्धिष्यते दशरथे पौरुषं मदवाप्तये। मत्सन्देशयुता वाचास्त्वत्तः श्रुत्वैव राघवः। पराक्रमविधिं वीरो विधिवत् संविधास्यति। सीताय वचनं श्रुत्वा हनुमान् मारुतात्मजः। शिरः सञ्झलिमादाय वाक्यमुत्तरमब्रवीत्। क्षिप्रमेष्यति काकुत्सा हार्यवृक्षप्रवरैर्वृतः। यस्ते युधि विजित्यारिं शोकं व्यपनयिष्यति। न हि पश्यामि मर्त्येषु नासुरेषु सुरेषु वा। यस्तस्य क्षिपतो बाणान् स्थातुमुत्सहते ग्रतः। अप्यर्कमपि पर्जन्यम् अपि वैवस्वतं यमम्। स हि सोढं रणे शक्तस्तव हेतिर्विशेषतः। स हि सागरपर्यन्तां महिं शासितुमीहते। त्वन्निमित्तो हि रामस्य जयो जनकनन्दिनी। तस्य तद्वचनं श्रुत्वा सम्यक् सत्यं सुभाषितं। जानकी बहुमेनेता वचनं चेदमब्रवीत्। ततस्तं प्रस्थितं सीता वीक्षमाणा पुनः पुनः। भर्तृस्नेहान्नित्वं वाक्यं सौहार्दादनुमानयत्। यदि वा मन्यसे वीर वासैकाहमरिन्दमा। कस्मिंश्चित् संवृते देशे विश्रान्तः स्वो गमिष्यसि। मम चेदल्पभाग्याय सन्निध्यात्तव वानरा। अस्य शोकस्य महतो मुहूर्तं मोक्षणं भवेत्। गते हि हरिशार्दूल पुनरागमनाय तु। प्राणानपि सन्देहो मम स्यान् नत्र संशयः। तव दर्शनजः सको भूयो मां परितापये।
दुःखा दुःखपरामृष्टां दीपयन्निव वानरा अयं च वीरसन्देहो तिष्ठतीव ममाग्रतः समहां स्वत्तः सहायेषु हर्यवृक्षेषु हरीश्वरा कथं नु खलु दुष्पारं तरिष्यन्ति महोदधिं तानि हर्युक्षसैन्यानि तौ वानरवरात्मजौ त्रयाणामेव भूतानां सागरस्यस्य लङ्घने शक्तिः स्याद्वैनतेयस्य तव वा मारुतस्य वा तदस्मिन् कार्यनिर्योगे वीरैवं दुरतिक्रमे किं पश्यसि समाधानां त्वं हि कार्यविदां वरः काममस्य त्वमेवैका कार्यस्य परिसाधने पर्याप्तः परवीरग्नयशस्यस्ते फलोदयः बलै समग्रैर्यदि मां रावणं जित्य संयुगे विजयी स्वपुरीं यायात् तत्तु मे स्याद्यः सर्करम् सरैस्तु संकुलां कृत्वा लङ्कां परबलार्दनः मां नय्येद्यति काकुत्स्थस्य सदृशं भवेत् तद्यथा तस्य विक्रान्तम् अनुरूपं महात्मनः भवेदाहवसूरस्य तदा त्वमुपपादय तदर्दोपहितं वाक्यं सहितं हेतुसंहितं निशम्य हनुमान् शेषं वाक्यमुत्तरमब्रवीत् देवि हर्युक्षसैन्यानाम् ईश्वर प्लवतां वरः सुग्रीवः सत्त्वसम्पन्नस्तवार्धे कृतनिश्चयः स वानरसहस्राणां कोटिभिरभिसंवृतः क्षिप्रमेष्यति वैदेही राक्षसानां निबर्हणः तस्य विक्रमसम्पन्नाः सत्त्ववन्तो महाबलाः मनः सङ्कल्पसम्पाता निदेशे हर्यस्थिताः येषां नो परिणादस्तात् न तिर्यक् सज्जते गतिः न च कर्मसु सीदन्ति महत्स्वमिततेजः असकृत्तैर्महोत्साहो ससागरधराधरा प्रदक्षिणीकृता भूमिर्वायुमार्गानुसारिभिः मद्विशिष्टाच्च तुल्याच्च सन्ति तत्र वनौकसः मत्तप्रत्यवरः कच्चित् नास्ति सुग्रीवसन्निधौ अहं तावदिहा प्राप्तः किं पुनस्ते महाबलाः न हि प्रकृष्ट प्रेष्यन्ते हीतरे जनाः तदलं परितापेन देवी शोको व्यपैतु ते एकोत्पातेन ते लङ्कां येष्यन्ति हर्यूतपा मम पृष्ठगतौ तौ च चन्द्रसूर्या विबोधितौ त्वत्सकाशं महासत्त्वौ नृसिंहावागमिष्यतः तौ हि वीरौ नरवरौ सहितौ रामलक्ष्मणौ आगम्य नगरीं लङ्कां सायकैर्विदमिष्यतः सगणं रावणं हत्वा राघवौ रघुनन्दनः त्वामादाय वरारोहे स्वपुरं प्रति यास्यति तदा स्वसि हि भद्रं ते भवत्वं कालकाङ्क्षिणी न चिराद्रक्षसे रामं प्रज्वलन्तमिवानलम् निहते राक्षसेन्द्रस्मिन् सपुत्रामात्यबान्धवे त्वं समेष्यसि रामेण शशाङ्केनेव रोहिणी क्षिप्रं त्वं देवि शोकस्य पारं यस्यसि मैथिली रावणं चैव रामेण निहतं द्रक्ष्यसे चिरात् एवमाश्वास्य वैदेहीं हनुमान् मारुतात्मजः गमनाय मतिं कृत्वा वैदेहीं पुनरब्रवीत्
तमरिघ्नं कृतात्मानां क्षिप्रं द्रक्षसि राघवम् लक्ष्मणं च धनुष्पाणिं लङ्काद्वारमुपस्थितम् न कदंष्ट्रायुधान् वीरान् सिंहशार्दूलविक्रमान् वानरान् वानरेणान्द्रान् क्षिप्रं द्रक्षसि सङ्गतान् शैलाम्बुदनिकाशानां लङ्कामलयसानुषु नर्दतां कपिमुख्यानाम् आर्ये युधान्यनेकशः स तु मार्माणि घोरेण ताडितो मन्मथेषु न शर्म लभते रामो सिंहार्दित इव द्विपः मा रुदो देवि शोकेन मा भूते मनसो प्रियम् सचीव पत्या सक्रेण भर्त्रा नातवती यसी रामद्विशिष्ट कोऽन्योऽस्ति कच्चित् सौमित्रिणा समः अग्निमारुतकल्पौ तो भ्रातरौ तव संश्रयौ नास्मिं चिरं वक्षसि देवि देशे रक्षगणैरुज्जिशितेति रौद्रौ न ते चिरदागमनं प्रियस्य क्षमस्व मत्सङ्गमकालमात्रम् इत्यार्षे श्रीमद्रामायणे आदिकाव्ये सुन्दरकाण्डे 1 सर्गः।